श्रीविष्णुस्तोत्रम् अदितिरुवाच। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा, तमादिपुरुषं देवं नमामि हार्थसिद्धये। सुरतो यं न जानन्ति च सूरयः, तं नमामि जगद्जेतुं सामायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका, आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्यक्तसङ्गानां शान्तानं करुणान्वणः, करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन, इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः, न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते, प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनि, उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु, मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत। ऋगजुःसामरूपाय सत्यस्वर्गतात्मने, षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा, तमादिपुरुषं देवं नमामि हार्थसिद्धये। सुरतो यं न जानन्ति च सूरयः, तं नमामि जगद्जेतुं सामायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका, आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्यक्तसङ्गानां शान्तानं करुणान्वणः, करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन, इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः, न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते, प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो
बाहुभ्यां क्षत्रियोजनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखात् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हाश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु हात्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियोजनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखात् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि हाश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु हात्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा
यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्थभावस्थं वन्दे ज्ञानसाक्षिणम् यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखात् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम् यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्थभावस्थं वन्दे ज्ञानसाक्षिणम् यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखात् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम् यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्
अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत। ऋगजुःसामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये। सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत। ऋगजुःसामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये। सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां
तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु हात्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्जेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु हात्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मंगलात्मने यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये सुरतो यं न जानन्ति च सूरयः तं नमामि जगद्जेतुं सामायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं
जगद्रूपं जगद्येतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत। ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने। यस्यावताररूपाणि आश्चर्यन्ति मुनीश्वरा तमादिपुरुषं देवं नमामि हार्थसिद्धये। सुरतोऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं सामायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्येतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिञ्चिल्क सेवा रक्षितमस्तका आपुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसङ्गिनं। यो देवस्यक्तसङ्गानां शान्तानं करुणाण्वणः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रितः न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मयोस्तपि योग्यानां दूरस्थ इव भासते प्रमाणातीतस्वभावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उरो वैश्यः समुत्पन्नः पद्यां शूद्रो भजायत। मनश्चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरिस्तथेन्द्रस्य प्राणादायुर्जायत। ऋगजुःषामरूपाय सत्यस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। इति श्री विष्णुस्तोत्रम् सम्पूर्णम्।